नमस्कार भक्तजनों। भक्तों, प्रति शनिवार श्री शनिदेव के विशेष मंत्र के जाप से यश, सुख, समृद्धि, कीर्ति, पराक्रम, वैभव, सफलता और अपार धन धान्य के साथ प्रगति के द्वार खुलते हैं। आज का यह मंत्र है शनि का वेदोक्त मंत्र। आइए इसका उच्चारण करते हैं। ॐ शमाग्निभिः करच्छनः स्तपन्त सूर्य शंवातो वा त्वरपा अपास्निधाः। ॐ शमाग्निभिः करच्छनः स्तपन्त सूर्य शंवातो वा त्वरपा अपास्निधाः। ॐ शमाग्निभिः करच्छनः स्तपन्त सूर्य शंवातो वा त्वरपा अपास्निधाः। ॐ शमाग्निभिः करच्छनः स्तपन्त सूर्य शंवातो वा त्वरपा अपास्निधाः। ॐ शमाग्निभिः करच्छनः स्तपन्त सूर्य शंवातो वा त्वरपा अपास्निधाः। ॐ शमाग्निभिः करच्छनः स्तपन्त सूर्य शंवातो वा त्वरपा अपास्निधाः। ॐ शमाग्निभिः करच्छनः स्तपन्त सूर्य शंवातो वा त्वरपा अपास्निधाः। ॐ शमाग्निभिः करच्छनः स्तपन्त सूर्य शंवातो वा त्वरपा अपास्निधाः। ॐ शमाग्निभिः करच्छनः स्तपन्त सूर्य शंवातो वा त्वरपा अपास्निधाः। ॐ शमाग्निभिः करच्छनः स्तपन्त सूर्य शंवातो वा त्वरपा अपास्निधाः। ॐ शमाग्निभिः करच्छनः स्तपन्त सूर्य शंवातो वा त्वरपा अपास्निधाः। ॐ शमाग्निभिः करच्छनः स्तपन्त सूर्य शंवातो वा त्वरपा अपास्निधाः। ॐ शमाग्निभिः करच्छनः स्तपन्त सूर्य शंवातो वा त्वरपा अपास्निधाः। ॐ शमाग्निभिः करच्छनः स्तपन्त सूर्य शंवातो वा त्वरपा अपास्निधाः। ॐ शमाग्निभिः करच्छनः स्तपन्त सूर्य शंवातो वा त्वरपा अपास्निधाः। ॐ शमाग्निभिः करच्छनः स्तपन्त सूर्य शंवातो वा त्वरपा अपास्निधाः। ॐ शमाग्निभिः करच्छनः स्तपन्त सूर्य शंवातो वा त्वरपा अपास्निधाः। ॐ शमाग्निभिः करच्छनः स्तपन्त सूर्य शंवातो वा त्वरपा अपास्निधाः। ॐ शमाग्निभिः करच्छनः स्तपन्त सूर्य शंवातो वा त्वरपा अपास्निधाः। ॐ शमाग्निभिः करच्छनः स्तपन्त सूर्य शंवातो वा त्वरपा अपास्निधाः। ॐ शमाग्निभिः। करच्छनः स्तपन्त सूर्यशंवातो वा त्वरपा अपास्निधाः। ॐ शमाग्निभिः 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 करच्छनः स्तपन्त सूर्यशं वातो वा त्वरपा अपास्निधाः। ॐ शमाग्निभिः करच्छनः स्तपन्त सूर्यशं वातो वा त्वरपा अपास्निधाः। भक्तों, इस मंत्र का जाप आप दिन में कम से कम एक माला अर्थात 108 बार इसका जाप करें। इस मंत्र का जाप करने से आपके जीवन में यश, सुख, समृद्धि, वैभव सभी का आगमन होगा। आपके जीवन में कोई कलेश नहीं रहेगा। आपको जीवन में हर प्रकार की सुख सुविधाएं प्राप्त होंगी। कारोबार में वृद्धि होगी और संतान सुख की प्राप्ति होगी। तो आप सभी भक्तजन एक साथ अपने हाथ उठाकर सच्चे श्रद्धा भाव से कहिए, जय श्री शनिदेव महाराज की जय।